नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य सप्तमभागस्य विषये आलोचनां कुर्मः। सप्तमभागस्य विषयस्य नाम भवति वैज्ञानिकाः कपिलाः। तर्हि आयान्तु विषयारम्भं कुर्मः। भारतवर्षे विश्वरचना विज्ञानस्य प्रवर्तकाः कपिलाः आसीत्। स आदौ एव भारते विश्वरचनायाः विषये पृथिवीस्थजनान् बोधयामास। स मनुवंशीय इति मनुते। कपिलस्य मातुः नाम देवहूती आसीत्। तस्य पितुः नाम इदानीम् अपि अज्ञातं वर्तते। कपिलस्य सांख्यशास्त्रस्योद्गमः प्राचीन साहित्यशास्त्रादेव समभूत्। गीतायां कपिलस्यापि उल्लेखः दृश्यते। गीतायाः आधारानुगुणम् आदिकपिलस्य कालः 6000 वर्षपूर्वमेव प्रतीयते। अन्यः एकः कपिलमुनिः राजस्थानप्रान्ते जनिम् अलभत। तज्जन्म अष्टमाथवा नवमशताब्द्योः मध्ये अभूत्। अयं च कपिलः राजस्थानस्य प्रसिद्धनगरस्य अजमेर जिल्लायाः निकटस्थ प्रसिद्ध पुष्करतीर्थस्य समीपे आसीत्। स राजस्थानस्य गंगानगर निवासी इति प्रतीयते। तदाश्रमः राजस्थानस्य बीकानेर जिल्लायाः कोलायतः इत्यत्र आसीत्। तत्र प्रतिवर्षम् उत्सवः पाल्यते। कपिलः आदौ एव अणुपरमाणु विषये गहनम् अध्ययनम् अकरोत्। कपिलस्य स्वलिखिता कापि रचना नोपलभ्यते। सांख्यकारिका कपिलस्य बहु परवर्ती ग्रन्थः भवति, किन्तु मूलरूपेण कपिलप्रणीतं सांख्यशास्त्रस्य परिवर्धितं संशोधितरूपं च भवतीति मन्तुं शक्यते। सांख्यशास्त्रे 25 तत्त्वानि स्वीकृतानि सन्ति। तानि च तत्त्वानि विश्वरचनायै सहायकानि भवन्ति। एतेषु 25 तत्त्वेषु पुरुषप्रकृतिः इति तत्त्वद्वयं प्रधानभूतं भवति। ज्ञानस्य भावे प्रकृतिः अंधा भवति। क्रियायाः अभावे पुरुषः निष्क्रियः नाम पंगुः भवति। पुरुष प्रकृति संयोगेन पंगन्धवन्यायेन द्वयोः लाभः जायते। पुरुष प्रकृति संयोगेन सृष्टिः रचना
संजायते प्रकृति पुरुषौ मोक्षबन्धयोः कारणभूतौ भवतः प्रकृतिः पुरुषास्तित्वमात्रेणैव स्वकार्यं सम्पादयति तस्याः कृते ईश्वरस्यावश्यकता न विद्यते। अतः अधिकांशजनाः सांख्यशास्त्रं निरीश्वरमिति वदन्ति। सांख्यशास्त्रे सृष्टिः सर्वान् एव पदार्थान् प्रधानरूपेण वर्णत्रयेण विभजते। अव्यक्तः नाम मूलप्रकृतिः, व्यक्ता नाम प्रकृतिविकारः पुरुषः इति प्रलयकाले व्यक्तपदार्थानां स्वरूपं नश्यति। तस्मात् कारणात् प्रकृतिपुरुषौ द्वौ केवलम् अवशिष्टौ भवतः। तावेव सांख्यशास्त्रमनादि अथवा अनन्तः मूलप्रकृतिः इति मनुते। पुरुष प्रकृति मूलतत्त्वाभ्यां सृष्टिरचना विधानस्य मूलग्रन्थः भवति सांख्यकारिका। अस्मिन् ग्रन्थे एवं उल्लिखितमस्ति यत् यद्यपि निर्गुणपुरुषः किमपि कर्तुं न शक्नोति तथापि प्रकृत्या साकं यदास्य संयोगः जायते तदा व्यक्तः पुरुषः स्वगुणेनैव सूक्ष्म उत स्थूलयोः व्यक्तायाः प्रकृत्याः सम्मुखे विस्तारयति। यथा वत्सस्य निकटे गौः दुग्धं प्रसारयति, यथा चुम्बकः अयसम् आकर्षयति, तद्वत् इयं प्रकृतिः पुरुषम् आकर्षयति। सांख्यशास्त्रे प्रकृतिम् अव्यक्ता इति उक्ता अस्ति। इमां च प्रकृतिम् इंद्रियाणि द्रष्टुं न शक्नुवन्ति। अस्यां प्रकृत्यां सत्वरजस्तमादीनां गुणानां न्यूनवृद्धि कारणात् अस्माभिः पदार्थरूपेण द्रष्टुं न पार्यते। श्रूयते, स्वद्यते, जिघ्र्यते, स्पृश्यते इति एतमेव नाम एतम एव पदार्थं सांख्यशास्त्रे व्यक्ताः इति वदन्ति। सांख्यशास्त्रस्य आद्य सिद्धान्तः भवति अयम् अस्मिन् संसारे किमपि वस्तु नोत्पद्यते इति। अद्य वयं सप्तमभागस्य विषये आलोचनां कृतवन्तः। श्वः अष्टमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।